ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. తృతీయోధ్యాయః, చాప్టర్ నంబర్ 3, శ్లోకా నంబర్ 26 till శ్లోకా నంబర్ 44, which is the end of chapter number 3. వేగభ్రమణ విక్షుణ్ణా వేగభ్రమణ విక్షుణ్ణా వేగభ్రమణ విక్షుణ్ణా వేగభ్రమణ విక్షుణ్ణా మహీతస్య వ్యశీర్యత మహీతస్య వ్యశీర్ష మహీతస్య వ్యశీర్యత మహీతస్య వ్యశీర్యత మహీతస్య వ్యశీర్యత లాంగూలేనాహతశ్చాబ్దిః లాంగూలేన హతశ్చాబ్ది లాంగూలేన హతశ్చాబ్దిః లాంగూలేన హతశ్చాబ్దిః ప్లావయామాస సర్వతః ప్లావయామాస సర్వతః ప్లావయామాస సర్వతః ప్లావయామాస సర్వతః ధృతశృంగవిభిన్నాశ్చ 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 ఖండం ఖండం యయుర్గణాః ఖండం ఖండం యయుర్ఘనాః ఖండం ఖండం యయుర్ఘనాః ఖండం ఖండం యయుర్ఘనాః శ్వాసానిలాస్తాశతశో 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 నిపేతుర్నభసోచలాః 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 ఇతి క్రోధసమాద్మాతం ఇతి క్రోధసమాద్మాతం ఇతి క్రోధసమాద్మాతం ఇతి క్రోధసమాద్మాతం. So everywhere you see this kra, pra, bra, all of these you have to hold the previous. So iti krodhasamadmatam. ఇతి క్రోధసమాద్మాతం ఇతి క్రోధసమాద్మాతం ఇతి క్రోధసమాద్మాతం. ఆపతంతం మహాసురం ఆపతంతం మహాసురం ఆపతంతం మహాసురం ఆపతంతం మహాసురం. దృష్ట్వా సా చండికా కోపం దృష్ట్వా సా చండికా కోపం దృష్ట్వా సా చండికా కోపం దృష్ట్వా సా చండికా కోపం. తద్వధాయ తదాకరోత్ తద్వధాయ తదాకరోత్ తద్వధాయ తదాకరోత్ తద్వధాయ తదాకరోత్. సాక్షిప్త్వా తస్య వైపాశం సాక్షిప్త్వా తస్య వైపాశం సాక్షిప్త్వా తస్య వైపాశం సాక్షిప్త్వా తస్య వైపాశం. అంబబంధం మహాసురం తంబబంధం మహాసురం తంబబంధం మహాసురం
स्तम्भबन्धं महासुरम् तत्याजमाहिषं रूपम् तत्याजमाहिषं रूपम् तत्याजमाहिषं रूपम् तत्याजमाहिषं रूपम् सोऽपि बद्धो महामृदे सोऽपि बद्धो महामृथे सोऽपि बद्धो महामृथे सोऽपि बद्धो महामृथे ततः सिंहो भवत्सद्यो ततः सिंहो भवत्सद्यो ततः सिंहो भवत्सद्यो ततः सिंहो भवत्सद्यो यावत्तस्याम्बिका शिरः यावत्तस्याम्बिका शिरः यावत्तस्याम्बिका शिरः यावत्तस्याम्बिका शिरः चिनत्ति तावत् पुरुषः छिनत्ति तावत् पुरुषः छिनत्ति तावत् पुरुषः छिनत्ति तावत् पुरुषः खड्गपाणिरधृष्यत खड्गपाणिरदृश्यत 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 तत एवाशु पुरुषम् तत एवाशु पुरुषम् तत एवाशु पुरुषम् तत एवाशु पुरुषम् देवी चिच्छेदसायकैः देवी चिच्छेदसायकैः देवी चिच्छेदसायकैः देवी चिच्छेदसायकैः तं खड्गचर्मणा सार्धम् तं खड्गचर्मणा सार्धं तं खड्गचर्मणा सार्धं तं खड्गचर्मणा सार्धं ततः सोऽभून्महागजः ततः सोऽभून्महागजः ततः सोऽभून्महागजः ततः सोऽभून्महागजः करेण च महासिंहम् करेण च महासिंहं करेण च महासिंहं करेण च महासिंहं तं च कर्षजगर्ज च तं च कर्षजगर्ज च तं च कर्षजगर्ज च तं च कर्षजगर्ज च कर्षतस्तु करं देवी कर्षतस्तु करं देवी कर्षतस्तु करं देवी कर्षतस्तु करं देवी खड्गेन निरकृन्तत खड्गेन निरकृन्तत खड्गेन निरकृन्तत खड्गेन निरकृन्तत ततो महासुरो भूयो ततो महासुरो भूयो ततो महासुरो भूयो ततो महासुरो भूयो माहिषं वपुरास्थितः माहिषं वपुरा स्थितः माहिषं वपुरा स्थितः माहिषं वपुरा स्थितः तथैव क्षोभयामास तथैव क्षोभयामास तथैव क्षोभयामास तथैव क्षोभयामास त्रैलोक्यं सचराचरम् त्रैलोक्यं सचराचरम् त्रैलोक्यं सचराचरम् त्रैलोक्यं सचराचरम् ततः
क्रुद्धा जगन्माता ततः क्रुद्धा जगन्माता ततः क्रुद्धा जगन्माता ततः क्रुद्धा जगन्माता चण्डिकापानमुत्तमम् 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 पपौ पुनः पुनश्चैव पपौ पुनः पुनश्चैव पपौ पुनः पुनश्चैव पपौ पुनः पुनश्चैव जहासारुणलोचना जहासारुणलोचन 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 ननर्दचासुरः सोऽपि ननर्धचासुरः सोऽपि ननर्धचासुरः सोऽपि ननर्धचासुरः सोऽपि बलवीर्यमधोद्वतः बलवीर्यमदोद्धतः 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 विषाणाभ्यां च शिक्षेप विषाणाभ्यां च चिक्षेप विषाणाभ्यां च चिक्षेप विषाणाभ्यां च चिक्षेप चण्डिकां प्रतिभूधरान् चण्डिकां प्रतिभूधरान् चण्डिकां प्रतिभूधरान् चण्डिकां प्रतिभूधरान् सा च तान् प्रहितांस्तेन सा च तान् प्रहितांस्तेन सा च तान् प्रहितांस्तेन सा च तान् प्रहितांस्तेन चूर्णयन्ती शरोत्करैः चूर्णयन्ती शरोत्करैः चूर्णयन्ती शरोत्करैः चूर्णयन्ती शरोत्करैः उवाच तं मधोद्धूत उवाच तं मदोद्धूत उवाच तं मदोद्धूत उवाच तं मदोद्धूत मुखरागाकुलाक्षरम् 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 देव्युवाच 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 गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ गर्ज गर्ज क्षणं मूढ मधु यावत् पिबाम्यहम् मधु यावत् पिबाम्यहम् मधु यावत् पिबाम्यहम् मधु यावत् पिबाम्यहम् मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव मया त्वयि हतेऽत्रैव गर्जिष्यन्त्याशु देवताः गर्जिष्यन्त्याशु देवताः गर्जिष्यन्त्याशु देवताः गर्जिष्यन्त्याशु देवताः ऋषिरुवाच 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 एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य एवमुक्त्वा समुत्पत्य
सारूढातं महासुरम् सारूढातं महासुरम् सारूढातं महासुरम् सारूढातं महासुरम् पादेनाक्रम्य कण्ठे च पादेनाक्रम्य कण्ठे च पादेनाक्रम्य कण्ठे च पादेनाक्रम्य कण्ठे च शूलेनैनमताडयत् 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 ततः सोऽपि पदाक्रान्तः ततः सोऽपि पदाक्रान्तस्ततः सोऽपि पदाक्रान्तस् ततः सोऽपि पदाक्रान्तस् Is it Krantas or Kantas in your book? क्रा गुरुजी Okay. KRA क्रा तया निजमुखात् तदा तया निजमुखात् तदा तया निजमुखात् तदा तया निजमुखात् तदा अर्धनिष्क्रान्त एवासीत् अर्थनिष्क्रान्त एवासीद् अर्थनिष्क्रान्त एवासीद् अर्थनिष्क्रान्त एवासीद् देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः देव्या वीर्येण संवृतः अर्धनिष्क्रान्त एवासौ अर्थनिष्क्रान्त एवासौ अर्थनिष्क्रान्त एवासौ अर्थनिष्क्रान्त एवासौ युध्यमानो महासुरः युध्यमानो महासुरः युध्यमानो महासुरः युध्यमानो महासुरः तया महासिना देव्या तया महासिना देव्या तया महासिना देव्या तया महासिना देव्या शिरश्छित्त्वा निपातितः शिरश्छित्त्वा निपातितः शिरश्छित्त्वा निपातितः शिरश्छित्त्वा निपातितः ततो हाहाकृतं सर्वं ततो हाहाकृतं सर्वं ततो हाहाकृतं सर्वं ततो हाहाकृतं सर्वं दैत्यसैन्यं ननाशतत् दैत्यसैन्यं ननाशतत् दैत्यसैन्यं ननाशतत् दैत्यसैन्यं ननाशतत् प्रहर्षं च परं जग्मुस् प्रहर्षं च परं जग्मुस् प्रहर्षं च परं जग्मुस् प्रहर्षं च परं जग्मुस् सकला देवतागणाः सकला देवतागणाः सकला देवतागणाः सकला देवतागणाः तुष्टुवुस्तां सुरादेवीम् तुष्टुवुस्तां सुरादेवीं तुष्टुवुस्तां सुरादेवीं तुष्टुवुस्तां सुरादेवीं सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः सह दिव्यैर्महर्षिभिः
सह दिव्यैर्महर्षिभिः जगुर्गन्धर्वपतयो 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 ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ननृतुश्चाप्सरो गणाः ॐ श्री जगदम्बार्पणमस्तु ॐ श्री जगदम्बार्पणमस्तु। थैंक यू Thank you, Guruji.